नमः सर्वेभ्यः। ध्येयमन्त्रेण अद्यतनकार्यक्रमस्य प्रारम्भं कुर्मः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा। ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन्। आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननु कुर्याम विश्वं शान्तिसमन्वितम्। दीपावली पर्वणः शुभाशयाः। हिंदू परंपरा मासस्य कार्यक्रमं प्रति भवतां हार्दं स्वागतम्। मम नाम मानव गर्गः। 10 वर्षेभ्यः संस्कृतभारती कार्यकर्ता अस्मि। साम्प्रतं भारतदेशे भाग्यनगरस्थोऽस्मि। अक्टोबर् मासः हिन्दुपरम्परा मासः। एतस्मिन् प्रसङ्गे संस्कृतभारत्या प्रतिदिनं हिन्दुपरम्परास्मरणमाख्यः कार्यक्रमः 2 दिनाङ्कतः 29 दिनाङ्कपर्यन्तम् आयोज्यमानः अस्ति। अयं कार्यक्रमः प्रतिदिनं पूर्वतटसमयानुसारं रात्रौ 9 वादने संस्कृतभारत्याः यूट्यूब् वाहिन्या प्रसार्यते। अद्य श्रुतिपरम्पराविषये अस्माकं बोधनं कर्तुम् आगतः वैदिकः ब्रह्मश्रीः नरेन्द्रकाप्रे महोदयः। जनसामान्याः वयं श्रुतिविषये कदाचित् किञ्चित् श्रुतवन्तः, तथापि नैके प्रश्नाः स्युः। श्रुतिः इत्युक्ते किम्? श्रुतिस्मृत्योः भेदः कः? वेदपठनस्य श्रवणस्य वा प्रभावः कः? इत्यादीनां प्रश्नानां समाधानं सत्रेऽस्मिन् प्रश्नोत्तररूपेण भविष्यति। आदौ वक्तृपरिचयः भवति। पवनमहोदय, कृपया भवान् वक्तृपरिचयं करोतु। नमो नमः। श्री गुरुभ्यो नमः। धन्यवादः मानव महोदय। नमः सर्वेभ्यः। मम नाम पवनकुमारः। 12 वर्षेभ्यः संस्कृतभारत्याः कार्यकर्ता अस्मि। सैन् फ्रान्सिस्को उपसागरप्रदेशे वसामि। हिन्दूपरम्परा मासस्य अङ्गत्वेन प्रतिदिनं प्रवर्तमाने हिन्दूपरम्परास्मरणकार्यक्रमे अद्य श्रुतिपरम्पराविषये किञ्चित् अवगन्तुं प्रयतामहे। अस्मान् अवगमयितुमेव उपस्थितः अस्ति वेदपारङ्गतः श्रीमान् नरेन्द्रकाप्रेवर्यः। महोदयः मूलतः महाराष्ट्रियः, भाग्यनगरे वसति। बहुः कालात् संस्कृतभारत्याः कार्यकर्ता अस्ति। साम्प्रतं महोदयः तेलङ्गाणा संस्कृतभारत्याः अध्यक्षः अस्ति। काप्रे महोदयः बहुभाषाकोविदः अस्ति। सः न केवलं वेदपण्डितः अपितु पुराणिकः च। कर्मकाण्डे निष्णातः श्री काप्रे महोदयः भारते अमेरिकादेशे च नैकानि होमयागादीनि कारितवान् अस्ति। बहवः वेदछात्राः प्रतिदिनं महोदयात् वेदशिक्षां प्राप्नुवन्ति। अस्माकं सौभाग्यं यत् प्रश्नोत्तररूपेण श्रुतिपरम्परां विशदीकर्तुं श्री नरेन्द्रकाप्रेवर्यः अङ्गीकृतवान् अस्ति इति। मेरीलैंड संस्कृतकेन्द्रस्य संयोजकः श्री लक्ष्मीनारायण महोदयः
प्रश्नोत्तरस्य अवधेः आरम्भं करोति। नमस्ते लक्ष्मीनारायण महोदय। नमस्ते पवन महोदय। नमस्कारः। मम नाम लक्ष्मीनारायणः। हम मेरलैंड राज्य कार्यकर्ता। प्रश्नोत्तरम् आरम्भं कुर्मः वा? आदिमः प्रश्नः। श्रुतिः इत्युक्ते किम् आचार्य? नमस्ते लक्ष्मीनारायणवर्य। अस्मिन् सन्दर्भे श्रुतिपरम्परा विषये वक्तुं यः सदवकाशः उपस्थितः तेन प्रसन्ना वयं। भवता पृष्टस्य प्रथमप्रश्नस्य श्रुतिः इत्युक्तौ किम् इत्यस्य समाधानम् एवं भवति। श्रवणद्वारा यत् ऋषयः सेतिहासान् वेदान् युगान्ते अन्तर्हितान् श्रुतवन्तः तत्सर्वमपि वाङ्मयं शब्दजातं श्रुतिः इति नाम्ना प्रसिद्धं भवति। सृष्टेः आरम्भकाले सर्वेपि वेदाः पूर्वकल्पस्य प्रलयसमये ये परमाकाशे विलीनाः अभवन् तान् वेदान् तान् शब्दान् ऋषयः तपसा श्रमेण च तद्विषये एकं वेदवाक्यमपि प्रसिद्धमस्ति। महाभारतस्य एकं वचनम् अपि प्रसिद्धमस्ति। तद्वेदवचनम् एवं प्रकृतो मनीषिणः अन्वैच्छन् देवास्तपसा श्रमेण तान् देवीं वाचगुं हविषा यजामहे सा नो दधातु सुकृतस्य लोके। इदं वेदवचनम् अस्मिन् विषये अस्मत्कृते मार्गदर्शकं भवति। यां वाचं मन्त्रकृतः मनीषिणः देवाः तपसा श्रमेण च अन्वैच्छन् तत्तेषाम् अन्वेषणं कथं पूर्णं जातं, कुत्र तैः शब्दाः वेदाः अन्विष्टाः, तर्हि अनन्ताकाशे विलीनाः वेदाः शब्दाः पुनः अत्यन्तं सूक्ष्म इंद्रियशक्त्या सूक्ष्म श्रवणशक्त्या तान् शब्दान् ते श्रुतवन्तः। यथा श्रुतं ते दर्शितवन्तः। तस्मात् ऋषिर्दर्शनात् इति उक्त्या वेदानां दर्शनं प्रकारेण श्रुतिः इत्युक्तौ वेदाः शब्दाश्च। अत्र महाभारतस्य वचनमपि एवं स्मर्यते। युगान्ते अन्तर्हितान् वेदान् सेतिहासान् महर्षयः लेभिरे तपसा पूर्वम् अनुज्ञाता स्वयंभुवा। वेदानां नित्यत्वमस्ति। शब्दस्य नित्यत्वं शाब्दिकाः वैयाकरणाः वेदान्तिनः अपि मन्यन्ते। तर्हि युगान्ते सर्वा अपि सृष्टिः यदा
महाप्रलये विलीना भवति तस्मिन् समये शब्दाः न नश्यन्ति, अपि तु शब्दाः नित्याः इति कारणेन ते तिष्ठन्ति एव। किञ्च तेषां युगान्ते विलीनानां शब्दानां श्रवणे योग्यता केषां भवति तर्हि ये अत्यन्तं तपःपूर्वकं श्रमेण अन्वेषणं कुर्वन्ति ते एव तेषां शब्दानां श्रवणे अधिकारिणः भवन्ति। ते एव ऋषयः इति वदामः। अतः श्रुतिः इत्युक्तौ वेदाः एवं सामान्यतया वयं वक्तुं शक्नुमः। अस्मिन् सन्दर्भे ऋग्वेदस्य दशममण्डलस्य एकः मन्त्रः अपि स्मर्तव्यो भवति। तत्र एवं भवति, यज्ञेन वाचः पदवीयमायन् तामन्वविन्दन् ऋषिषु प्रविष्टाम्। वाचः पदवी एते प्राप्तवन्तः। अत्र वाचः पदवी इत्युक्तौ वेदाः एव। तान् सर्वान् वेदान् एते ऋषयः दृष्टवन्तः, श्रुतवन्तः। ततश्च मूलतः यद्यपि श्रुतिशब्देन वेदाः यत् युगान्ते अन्तर्हितानां वेदानां प्रथमवारश्रवणं सम्पन्नं तेन कारेण श्रुतिः इति शब्दः वेदानां कृते प्रसिद्धः अस्ति, तथापि केवलं तेन एकेनैव कारणेन वेदाः श्रुतिः इति पर्याप्तं न भवति। यतोहि न केवलं सृष्ट्यादौ अपि तु अद्यतनकालपर्यन्तम् अपि इदानीम् अपि वेदानां यत् पठनं तत्सर्वं श्रवणमूलकं, श्रवणपूर्वकं, श्रवणाधीनं, श्रवणप्रमाणेन एव जायते, जायमानमस्ति, अजायत, भविष्यति च इति कारणेन श्रुतिः इति शब्दः वेदानां कृते अत्यन्तं समीचीनतया प्रधानतया च। तत्र श्रुतिः इत्युक्तौ केवलं वेदाः इति कथनं पर्याप्तं न, यतोहि संगीतस्य अध्ययनमपि श्रवणेन एव भवति। आयुर्वेदादीनां विशिष्टानां विज्ञानशास्त्राणाम् अपि अध्ययनं श्रवणपरम्परया एव भवति। तथैव सम्प्रदायान्तर्गतानां सदाचाराणाम् अध्ययनं, रक्षणम्, अनुष्ठानम् एतत् सर्वमपि श्रवणप्रधानम् एव अस्ति। इति कारणेन एताः सर्वाः अपि विद्याः श्रुतिशब्दवाच्याः भवन्ति। तथापि प्रधानतया, यतोहि वेदोऽखिलो धर्ममूलं, वेदात् सर्वं प्रसिद्ध्यति, वेदाः सर्वहितार्थाय, एवं वेदानां विषये यत् प्राधान्यं, मूलत्वम्, अनादित्वम्, अपौरुषेयत्वं, स्वतः प्रामाण्यम् एवं विशेषाः सन्ति। तेन तैः कारणैः वेदानां विषये एव मुख्यतया श्रुतिः अयं शब्दः वेदे, शास्त्रे, लोके सर्वत्र प्रसिद्धः अस्ति। अहं मन्ये एतावत् समाधानं पर्याप्तम् अस्य प्रश्नस्य। अस्तु, धन्यवादः। अग्रिमः प्रश्नः। वदतु। श्रुतिस्मृत्योः भेदः कः आचार्य? अस्तु, उत्तमम्। श्रुतिः नाम वेदः अस्माभिः अवगतम्। यत् ऋषयः
श्रुत्वा अवगतवन्तः यत् अवगतं तस्य धर्मस्य अनुष्ठानं कृतवन्तः दीर्घकालम् अनुष्ठानेन तस्य धर्मस्य परिणामरूपम् उत्तमं फलं ते अनुभूतवन्तः साक्षात्कृतवन्तः तादृशानाम् उत्तमानां ऋषीणाम् अनन्तरं शिष्यबोधाय यः उपदेशः सः उपदेशः ते स्वभावैः स्ववाक्यैः कुर्वन्ति कारयन्ति किंच तानि स्वरचितानि वाक्यानि स्वकथितानि वाक्यानि स्वलिखितानि वाक्यानि किं मूलानि भवन्ति तर्हि श्रुतिमूलानि भवन्ति नाम स्मरणमूलानि भवन्ति तर्हि स्मरणं स्मृतिः इत्युक्तौ यत् स्मृतं तदुक्तं स्मरणेन यत् प्रतिपादितं स्मरणपूर्वकं यद् उक्तं तन्नाम स्मृतिः तर्हि कस्य स्मरणं श्रुतस्य स्मरणम् अनुष्ठितस्य स्मरणम् अधीतस्य स्मरणम् अनुभूतस्य स्मरणम् तत् ऋषीणां यत् स्मरणं तत् स्मरणमपि धर्मे प्रमाणं भवति इति धर्मशास्त्रव्यवस्थायां धर्मस्य चत्वारि लक्षणानि प्रतिपादितानि भवन्ति मुख्यतया श्रुतिः प्रथमं लक्षणं तदनु स्मृतिः तदनु सदाचारः तदनु स्वस्य आत्मनः प्रियं तदेव स्मृतिकाराः वदन्ति श्रुति स्मृति सदाचारः स्वस्य च प्रियमात्मनः एतच्चतुर्विधं प्राहुः साक्षात् धर्मस्य लक्षणम् श्रुत्यनुकूलं श्रुति अविरुद्धं तथा च वेद प्रतिपादितस्य धर्मस्य स्वानुष्ठानपूर्वकं फलं दृष्ट्वा तदनन्तरं धर्मस्य यत् प्रवचनम् उपदेशः तत् प्रवचनात्मकम् उपदेशात्मकं ऋषिनिर्मितं ऋषिप्रोक्तं वाङ्मयं स्मृतिः इति शब्देन प्रसिद्धं भवति स्मृतयः यद्यपि बह्व्यः सन्ति तत्र स्मृतीनामपि द्वैविध्यं वदन्ति वेदानुकूलाः स्मृतयः वेदानुगामिन्यः स्मृतयः वेदविरुद्धाः स्मृतयः तत्रैव वयं पश्यामः आस्तिकत्वं नास्तिकत्वं तत्र आस्तिकत्वम् इत्यत्रापि वेदप्रामाण्यमेव प्रधानं नास्तिकत्वम् इत्यस्य अर्थः यः वेदप्रामाण्यम् अनङ्गीकृत्य अस्वीकृत्य तद्विरुद्धं स्वबुद्ध्या केवलं तर्कैः किमपि प्रतिपादयति ताः सर्वाः कुदृष्टयः अधमा स्मृतयः इति यथा जैनानां ये ते किं वदन्ति तेषां गुरवः तेषामपि स्मृतयः सन्ति
बुद्धः अस्ति तस्यापि स्मृतिः अस्ति। एवं केषाञ्चन ऋषीणामपि तादृश्यः स्मृतयः उपलभ्यन्ते यासु स्मृतिषु वेदसिद्धान्तविरुद्धं प्रतिपादितं भवति। किञ्च ताः स्मृतयः न प्रमाणाः भवन्ति। धर्मे का स्मृतिः प्रमाणं? तर्हि या स्मृतिः वेद अविरुद्धं वदति। वेद अविरुद्धकथनं तदपि साक्षात्कृत्य, तस्मात् साक्षात्कृतधर्माणः ऋषयो बभूवुः इति एका उक्तिः शास्त्रे प्रसिद्धा। ऋषिः कः इत्युक्तौ साक्षात्कृतधर्माणः। यैः वेदप्रतिपादिताः धर्माः साक्षात्कृताः। धर्मस्य साक्षात्करणम् इत्यस्य अर्थः कः? धर्मस्य आचरणेन धर्मफलस्य अनुभवः एव खलु साक्षात्करणम्। धर्मः इति कश्चन अक्षिविषयः नास्ति यस्य साक्षात्करणं भवेत्। धर्माचरणस्य फलम् अक्षिविषयः भवति। अतः साक्षात्कृतधर्माणः ऋषयः बभूवुः। तादृशानां ऋषीणां यानि वचनानि तानि स्मृतिवचनानि इति। तदर्थमेव वयं रघुवंशे पश्यामः, द्वितीये सर्गस्य द्वितीये श्लोके महाकविः कालिदासः वदति, तां तस्याः खुरन्यासमपांसुलानां तस्याः खुरन्यासपवित्रपांसुम् अपांसुलानां धुरिकीर्तनीया मार्गं मनुष्येश्वर धर्मपत्नी श्रुतेरिवार्थं स्मृतिरन्वगच्छत्। तस्याः खुरन्यासपवित्रपांसुम् अपांसुलानां धुरिकीर्तनीया मनुष्येश्वर धर्मपत्नी मार्गम् अन्वगच्छत्। उपमानं तत्र वदति कालिदासः, श्रुतेः इव स्मृतिः। श्रुतेः अर्थं स्मृतिः इव, श्रुतेः अर्थं स्मृतिः इव अन्वगच्छत्। श्रुतेः अर्थं यथावत् या अनुगच्छति सा उत्तमा स्मृतिः, सा वैदिकी स्मृतिः, सा स्मृतिः अस्माभिः ग्राह्या भवति। अयमेव भावः भगवत्पूज्यपादाः शङ्कराचार्याः साधनापञ्चके अपि वदन्ति। दुस्तर्कात् सुविरम्यतां श्रुतिमतस्तर्कोऽनुसन्धीयताम्। दुस्तर्कः त्याज्यः, श्रुतिमतस्तर्कः अनुसन्धेयः। एवं प्रकारेण स्मृतिः इत्युक्तौ धर्मस्य द्वितीयं लक्षणम्। अस्मिन् विषये अन्यदपि एकं वचनं प्रसिद्धं भवति, वेदोऽखिलो धर्ममूलं स्मृतिशीले च तद्विदाम् आचारश्चैव साधूनाम् आत्मनस्तुष्टिरेव च। तर्हि अखिलः वेदः धर्ममूलम् अस्ति, तत्तु प्रधानं मुख्यं। किञ्च अस्माकं जीवने धर्मनिर्णयप्रसङ्गे प्रतिक्षणं वेदवाक्यं न दृश्यते अथवा न स्फुरति, अथवा तस्य अवगमनं क्लेशाय भवति। तर्हि तस्याम् अवस्थायां किं कर्तव्यं भवति? तर्हि स्मृतिशीले च तद्विदाम्। अत्र तद्विदां नाम वेदविदाम्। ये वेदविदः ऋषिकल्पाः ज्येष्ठाः सदाचारसम्पन्नाः, तेषां स्मृतिः, तेषां शीलं। तस्मात् तत्र द्विवचनं दत्तं, केवलं स्मृतिः एव प्रमाणमिति न, अपि तु शीलमपि प्रमाणं। शीलम् आचरणं, स्मृतिः स्मरणपूर्वकं तैः कथितं।
तर्हि यथा श्रुतिः वेदः धर्मस्य मूलं भवति तथा तदनन्तरं द्वितीयं धर्मप्रमाणं किं? तर्हि स्मृतिः तथैव तेषाम् आचरणं स्मृतिशीले च तद्विदाम् एवं चिन्तनेन अवगम्यते यत् ऋषीणां यत् अनुभवपूर्वकं वेदधर्मस्य प्रवचनं तन्नाम स्मृतिः। ताः स्मृतयः अनेकाः सन्ति। सर्वाः अपि स्मृतयः धर्मविषये प्रमाणं भवन्ति। अहं मन्ये भवत्पृष्टस्य द्वितीयस्य प्रश्नस्य इदं समाधानम् इदानीं पर्याप्तम्। अग्रिमः प्रश्नः। अस्तु आचार्य, हाँ। वेदस्य संहितादयः भागाः के? संहितादयः भागाः इत्युक्तौ वस्तुतः या शास्त्रीया दृष्टिः अथवा संप्रदाय बुद्धिः सा तु भिन्ना अस्ति। तत्र तु महर्षिः आपस्तम्भः वदति मन्त्रब्राह्मणयोर्वेदनामधेयम्। मन्त्राः वेदस्वरूपं, ब्राह्मणानि वेदस्वरूपम्। एवं प्रकारेण मंत्राणां संग्रहः प्रायः एकत्र दृश्यते, ब्राह्मणानां संग्रहः प्रायेण एकत्र दृश्यते। मंत्रसंग्रहात्मकं ब्राह्मणसंग्रहात्मकं सर्वमपि वाङ्मयजातं वेदः इति सामान्यतया सिद्ध्यते। अत्र मंत्राः इत्युक्तौ येषां कर्मसु साक्षात् विनियोगः। उदाहरणार्थं विष्णोः पूजनाय पुष्पाणि समर्पितव्यानि अथवा षोडशोपचाराः तत्र आवश्यकाः। तर्हि तान् षोडशोपचारान् कथं समर्पयामः इत्युक्तौ तद्विषयकानि द्रव्याणि तु भवन्त्येव, तेषां क्रमः अपि भवत्येव। तत्र हस्तमुद्रादयः अपि भवन्त्येव, पात्रादीनि भवन्त्येव। किञ्च वचसा किं? तर्हि मन्त्रपठनं। तर्हि ये षोडशोपचाराः लोके सर्वत्र प्रसिद्धं भवति, हिन्दूनां पूजा पद्धति इत्युक्तौ तत्र षोडशोपचारैः पूजनं क्रियते। तर्हि षोडशोपचाराः इत्युक्तौ आवाहनम्, आसनं, पाद्यम्, अर्घ्यम्, आचमनीयम् एवं क्रमेण भवन्ति। तर्हि प्रत्येकस्य उपचारस्य समर्पणसमये यद् वेदवाक्यं पठ्यते सः मन्त्रः। तथा च अनेन मन्त्रेण आवाहनं कर्तव्यम्, आसने अयं मन्त्रः प्रयोक्तव्यः, पाद्यार्थम् एषः मन्त्रः भवति, अर्घ्यस्थाने एषः मन्त्रः। एवं यद् वेदवाक्यं बोधयति तद् वेदवाक्यं ब्राह्मणमिति। नाम विधिवाक्यं विधेयवाक्यम् एवं वस्तुतः वेदस्य स्वरूपम्। तर्हि आधानप्रभृति सत्रपर्यन्तं यानि वैदिकानि कर्माणि श्रौतानि ततश्च स्मार्तानि कर्माणि, तानि सर्वाणि अपि कर्माणि कर्तुं बोधकानि वचनानि ब्राह्मणवचनानि। तत्र यद् वाक्यम् उक्त्वा
कर्म कर्तव्यं सः मन्त्रः। एवं मन्त्रब्राह्मणयोर्वेदनामधेयं मीमांसकानां तथा च याज्ञिकानाम् एषः सम्प्रदायः परम्परा च। किञ्च गच्छता कालेन लोकव्यवहारे यत्र मन्त्राणां सङ्ग्रहः सः वेदभागः संहितापदवाच्यः इति एवं जातम्। पुनः यः वेदभागः बोधकः सः सर्वोऽपि ब्राह्मणग्रन्थवाच्यः इति तत्रापि पुनः काण्डद्वयोपपाद्यः वेदः इति मीमांसकाः, कर्मकाण्डं ज्ञानकाण्डम् इति। किञ्च तत्र कर्मकाण्डज्ञानकाण्डयोर्मध्ये उपासनाकाण्डम् अपि अस्ति इति एकः भावः, नाम तादृशं निदर्शनं दृश्यते। तत्र एवं जातं कर्मकाण्डे विनियुक्तानां मन्त्राणां भागः संहितारूपेण, विधेयवाक्यानां विधिवाक्यानां वेदानां संग्रहः ब्राह्मण इति शब्देन, उपासनाकाण्ड सम्बद्ध वेद भागस्य आरण्यकम् इति संज्ञा, ज्ञानकाण्डस्य वेदभागस्य उपनिषत् इति वा वेदान्तशास्त्रमिति वा संज्ञा। एवं प्रकारेण इदानीं व्यवहारे संहिता, ब्राह्मणम्, आरण्यकम्, उपनिषदः एवं चतुर्विधाः ग्रन्थाः अवेदशब्दवाच्याः इति वक्तुं शक्यते, वक्तव्यम्। तत्र केचन विरोधिनः अपि सन्ति, न अङ्गीकुर्वन्ति। तेषां भावः केवलं संहिताभागः एव वेदभागः, वेदः, ब्राह्मणभागः अथवा उपनिषदः अथवा उपासनाकाण्डं तत्सर्वं पौरुषेयमेव, तत् तेषां स्वतः प्रामाण्यं यथा वेदस्य स्वतः प्रामाण्यं तथा नास्ति इति वदन्ति। किञ्च यः मुख्यः सम्प्रदायः सनातनसम्प्रदायः, सनातनवैदिकपद्धतिः, तत्र तु संहिता, ब्राह्मणम्, आरण्यकम्, उपनिषदः एतत् सर्वं मिलित्वा वेदः इति वदामः। तत्सर्वं मिलित्वा एव वेदस्य पूर्णता इत्यपि वदन्ति। तत्र 12 वर्षाणि वेदाध्ययनं कर्तव्यम् इत्यत्र वेदाध्ययनम् इत्यस्य अर्थः कः इति कश्चन यजुर्वेदी स्यात् इति चिन्तयतु। तर्हि सः तैत्तिरीयसंहितां पठेत्, तदनन्तरं तैत्तिरीयं ब्राह्मणं पठेत्, तदनन्तरं तैत्तिरीयम् उपनिषत् पठेत्, तैत्तिरीयम् आरण्यकं च अपि पठेत्। एवं पठनानन्तरमेव तस्य यजुर्वेदाध्ययनं सम्पूर्णमिति अथवा शाखाध्ययनं पूर्णमिति अथवा अशीतिद्वयं सम्पूर्णमिति वदन्ति। केवलं कृष्णयजुर्वेदे एव विशेषः यत् संहितायां, नाम संहिता नामकस्य प्रसिद्धस्य ग्रन्थस्य मध्ये ब्राह्मणमपि अस्ति। ब्राह्मणम् इति नाम्ना प्रसिद्धे ग्रन्थे मन्त्राः अपि सन्ति, नाम उभयत्र मन्त्राः सन्ति, उभयत्र ब्राह्मणमस्ति। केवलं कृष्णयजुर्वेदे एव एवं व्यवस्था दृश्यते। ऋग्वेदे, सामवेदे, अथर्ववेदे च स्पष्टता भवति। संहिताग्रन्थाः इत्युक्तौ केवलं तत्र मन्त्राः एव भवन्ति। ब्राह्मणग्रन्थः
स्वतन्त्रः भवति, आरण्यकग्रन्थः स्वतन्त्रः भवति। आरण्यकग्रन्थस्य अन्तर्भागित्वमेव उपनिषदाम् इति ऋग्वेदे स्थितिः अस्ति। सामवेदे संहिताभागः स्वतन्त्रः भवति, तत्र अनेकानि ब्राह्मणानि सन्ति। तत्र छान्दोग्योपनिषत् इति यदस्ति वस्तुतः सोऽपि ब्राह्मणग्रन्थः एव, किञ्च तत्र ज्ञानकाण्डं प्रतिपादनम् इति कारणेन उपनिषत् इति संज्ञा। एवमेव अथर्ववेदस्य। अहं मन्ये भवता पृष्टस्य प्रश्नस्य एतावत् समाधानम् इदानीम् अहं वदामि। यदि अधिकं ज्ञातुम् इच्छति तर्हि पुनः तद्विषये अग्रे चर्चा भवतु। इदानीम् अहं विरमामि। आचार्य, अग्रिमः प्रश्नः। श्रुतिपरम्परां रक्षितुम् अस्माकं पूर्वजैः अनुसृताः प्रकृतिविकृतिपाठाः के? उत्तमः अयं प्रश्नः। अस्य एकस्य प्रश्नस्य समाधानाय वस्तुतः स्वतन्त्रतया अंशद्वयं वा अंशत्रयम् अपेक्षितं भवति। अतः एव अत्यन्तं संक्षेपेण वदामि। तत्र वेदानां प्रकृतिः इत्यस्य अर्थः अक्षरानुपूर्विक्रमः। यथा पश्यतु, अग्निमीळे पुरोहितम् अथवा इषेत्वोर्जेत्वा अथवा अग्नायाहि वीतये अथवा शन्नो देवीरभिष्टये वाक्यानि सर्वे जानन्ति। अत्र अग्निमीळे पुरोहितम् इमानि 8 अक्षराणि अनेनैव क्रमेण पठितानि चेत् सः प्रकृतिपाठः इति। यतोहि एवम् अक्षराणाम् आनुपूर्विक्रमः वेदस्य प्रकृतिः इति। अत्र प्रकृतिः इत्युक्तौ स्वरूपमिति। यत्र अक्षराणाम् आनुपूर्विक्रमः परिवर्तितो भवति, तत्र क्वचित् अक्षराणां परिवर्तितो भवति, क्वचित् पदानां परिवर्तितो भवति। एकस्य अक्षरस्य परिवर्तनं न भवति, यतोहि कुत्रचित् पदं 2 अक्षरं भवति, कुत्रचित् 3 अक्षरं भवति, कुत्रचित् 4 अक्षरं भवति, कुत्रचित् पदं 5 अक्षरं भवति। वयं पदानां विषये जानीमः, सुप्तिगन्तं पदमिति। यथा महर्षिः पाणिनिः व्याकरणशास्त्रे परसन्निकर्षसंहिता इति वदति, तच्च संहितातत्त्वम् अक्षराणां सन्धिविषये प्रमाणं भवति। तथैव महर्षिः यास्काचार्यः निरुक्तशास्त्रकारः पदप्रकृतिसंहिता इति एकं लक्षणं वदति। नाम पदानि एव संहितायाः प्रकृतिः। तर्हि पदानाम् आनुपूर्विक्रमः एव प्रधानः। यत्र पदानाम् आनुपूर्विक्रमः विपरीतो भवति सः पाठः विकृतिपाठः इति भवति। यत्र पदानाम् आनुपूर्विक्रमः यथावत् तिष्ठति सः पाठः प्रकृतिपाठः इति भवति। अत्र चिन्तनीयं, तत्र प्रकृतिपाठेषु 3 पाठाः सन्ति। यदा प्रकृतिपाठाः इति वदामः तत्र 3 पाठानाम् अन्तर्भावः भवति। प्रथमः पाठः नाम संहितापाठः, यथावत् मन्त्रस्य उच्चारणं संहितापाठः। द्वितीयः पाठः भवति पदपाठः। तृतीयः पाठः भवति क्रमपाठः। अत्र संहितापाठः, पदपाठः, क्रमपाठः इमाः संज्ञाः सामान्याः। एतेषां पाठानाम् एव
यदि शास्त्रीयाः संज्ञाः पश्यामः तर्हि निर्भुजपाठः, प्रतृण्णपाठः, उभयमन्तरेण पाठः इति प्रसिद्धमस्ति शास्त्रेषु। संहितापाठः इत्युक्तौ निर्भुजपाठः, प्रतृण्णपाठः इत्युक्तौ पदपाठः, उभयमन्तरेण पाठः इत्युक्तौ क्रमपाठः। एते त्रयः पाठाः प्रकृतिपाठाः। एतेषु त्रिषु पाठेषु पदानाम् आनुपूर्विः यथावत् भवति। ततः परं वेदस्य रक्षणार्थं ऋषयः विशेषं प्रयत्नं कृत्वा नूतनान् अष्टविधान् पाठान् कल्पितवन्तः। तेषां जटा, माला, शिखा, रेखा, ध्वजो, दण्डो, रथो, गणः एवं संज्ञा अस्ति। तत्र अष्टौ विकृतयः प्रोक्ताः क्रमपूर्वाः महर्षिभिः इति महर्षिः व्याडिः स्वशिक्षायां बोधयति। एवं अष्टौ विकृतिपाठाः, त्रयः प्रकृतिपाठाः। अत्र लोके प्रायः इदानीं संहितापाठः सर्वे जानन्ति, पठन्ति। यत्र कुत्राचित् अनुष्ठानेषु वा, पारायणेषु वा, यज्ञेषु वा, आशीर्वचनेषु वा, वेद अध्ययने अध्यापने वा मुख्यतया संहितापाठः एव पठ्यते, पठनीयः भवति। अध्ययनार्थं पदपाठः परमावश्यकः। तत्स्वरूपरक्षणार्थं वा भवतु, अर्थरक्षणार्थं वा भवतु, प्रयोगरक्षणार्थं वा भवतु, पदपाठं विना वयं सामान्यतया पश्यामः एकस्य संस्कृतश्लोकस्य अवगमनाय अपि आदौ पदज्ञानम् आवश्यकं भवति। अशोचानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे एवं वाक्यकथनेन यः सामान्यतया संस्कृतं जानाति तस्य अवगमनं न भवति। अपि तु अशोच्यान् अन्वशोचः त्वं प्रज्ञावादान् च भाषसे एवं पदानि विभक्तानि सन्ति इति तेन ज्ञातव्यं भवति। पदज्ञानानन्तरमेव सः किं पदं प्रथमा विभक्तौ, किं पदं द्वितीया विभक्तौ, अत्र कर्तृपदं किं, क्रियापदं किम्, एतत् सर्वम् अवगच्छति, अन्यथा नावगच्छन्ति। तदर्थमेव वयं यद्यपि संस्कृतं वदामः तथापि रामायणादिसाहित्यबोधे कष्टमनुभवामः। यतोहि पदच्छेदस्य सम्यक् परिज्ञानं नास्ति। यदि साहित्यग्रन्थानाम् एव अवगमने पदज्ञानस्य तावत् प्राधान्यं भवति, तर्हि वेदस्य अवगमने पदज्ञानं विना कथं शक्यते? तस्मात् पदपाठः अत्यन्तं प्रधानः भवति। तदनन्तरं क्रमपाठः। यतोहि पदपाठसमये संहितापाठस्य किञ्चित् परिवर्तनं दृश्यते सामान्यबुद्ध्या। तेन विस्मरणमपि भवति, सन्देहः अपि भवति। विस्मृतेः सन्देहानां निवारणाय क्रमपाठः भवति। क्रमपाठेन पुनः संहितायाः पदानां च योजनं कृत्वा द्वयस्यापि स्मरणं सः करोति। संहितायाः अपि संहिताम् अपि स्मरति, पदानि अपि स्मरति, क्रमञ्च पठति। तस्मादेव क्रमपाठिनम् एव
अवधानी इति संज्ञा लोके प्रसिद्धा अस्ति। एषः अवधानी, अवधानी इत्युक्तौ सः अवधानेन पठति। तर्हि किं तेन अवधीतं? तर्हि संहितापाठः एवम् अस्ति, पदपाठः एवम् अस्ति। एतद्वयमपि स्मरन् सः क्रमं पठति, तत् तस्य अवधानं। ततः परम् अष्टौ विकृतिपाठाः, तेषां नामानि कथितानि। यदि उदाहरणानि अहं वदामि तर्हि समयः पर्याप्तो न भवेत्, तथापि अत्यन्तं लघुतया किमपि स्मारयामि। अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विजम् इदमेकं वाक्यम्। अथवा सर्वेषां प्रसिद्धं किमपि वेदवाक्यं पश्यतु। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्या आसन्। मन्त्रपुष्पे पठन्ति इति कारणेन सर्वे जानन्ति। अत्र पदपाठं पश्यामः। यज्ञेन यज्ञम् अयजन्त देवाः तानि धर्माणि प्रथमानि आसन्। एवम् अस्य पदानि भवन्ति। अत्र किं भवति पश्यन्तु। यज्ञेन यज्ञमयजन्त, एवं संहितायां स्वरः अस्ति। तत्र मकारः, मकारस्यापि स्वरितस्वरः। पदपाठे किं जातं? यज्ञेन यज्ञम् अयजन्त, मकारो गतः अकारः श्रूयते। पुनः चतुर्णामपि अनुदात्तः आगतः। बालः अत्र सन्दिह्यति। सन्देहनिवारणार्थं क्रमपाठः भवति। यज्ञेन यज्ञं यज्ञमयजन्त अयजन्त देवाः देवास्तानि तानि धर्माणि धर्माणि प्रथमानि प्रथमान्या आसन् आसन्नित्या आसन्। एवं क्रमपाठः। तर्हि संहितापाठः, पदपाठः, क्रमपाठः एवं त्रयः पाठाः प्रकृतिपाठाः भवन्ति। अष्टौ विकृतिपाठाः। तत्र इदानीं लोके घनपाठः एव प्रसिद्धः। अन्ये पाठाः अधिकतया प्रसिद्धौ न सन्ति। तथापि जटापाठं सर्वे पठन्ति। किञ्च मालाशिखा रेखा ध्वजदण्डरथानां तु इदानीं पाठकाः अपि विरलाः। तत्र सन्ति बहूनि कारणानि। किञ्च घनपाठस्तु प्रसिद्धः। घनपाठेन सर्वस्यापि रक्षणम् अत्यन्तं सुदृढतया भवति। तत्र विकृतिः इत्युक्तौ किं तावदेव उक्त्वा अहं विरमामि। यथा मया पूर्वम् कथितं पदानां वा अक्षराणां वा या आनुपूर्विः, आनुपूर्वेः विपरीतकरणं विकृतिः। तर्हि उदाहरणं पश्यतु। यज्ञेन यज्ञं यज्ञेन यज्ञम् अयजन्त, एवं क्रमः अस्ति। नाम पदानां मन्त्रस्य स्वरूपम् एवमस्ति। अत्र विकृतिपाठे किं भवति? यज्ञेन यज्ञं यज्ञै यज्ञेन यज्ञेन यज्ञं, नाम यज्ञेन यज्ञम् अयं तु प्रकृतिपाठः। किञ्च यज्ञं यज्ञेन अयं विकृतिपाठः। नाम यज्ञं पदम् आदौ उक्त्वा अनन्तरं यज्ञेन इति पदं, नाम पूर्वपदं उत्तरपदं भवति, उत्तरपदं पूर्वपदं भवति। अयं विकारो जातः। अत्र पदोच्चारणे विकारो जातः इति कारणेन एषः विकृतिपाठः। एवं स्थितिः। एवं अष्टविधाः विकृतिपाठाः सन्ति। तेषां विषये पृथक्तया एकं सत्रम् आवश्यकम्। इदानीम् एतावता अग्रे अग्रे गच्छामः। धन्यवादः आचार्य। समयस्य अभावात् अन्तिमप्रश्नः। अवश्यम्। आचार्य, अत्र स्थितान् हिन्दून्, विशेषतया अत्रैव जातान् बालान् अस्मिन् श्रुतिपरम्परा यज्ञे कथं योजयामः? उत्तमम् उत्तमम्। वस्तुतः इदं सर्वम् अमेरिकादेशे इदानीं जायमानम् अस्ति। अत्र नूतनं किमपि नास्ति। अमेरिकादेशे सर्वे जानन्ति। मासद्वयात् पूर्वं डल्लास् नगरे
द्विसहस्राधिकं जनाः यत्र आबालस्त्रीवृद्धाः उपविष्टाः सर्वैः एककण्ठेन 700 श्लोकात्मकस्य गीताग्रन्थस्य पारायणम् उत्तमरीत्या कृतम्। तद्गीता अध्ययनं सः एव श्रुतिपरम्परा। सः केवलं पुस्तकं दृष्ट्वा पठति वा, पुस्तकं दृष्ट्वा गीतापाठं सः जानाति वा, करोति वा, कर्तुं शक्नोति वा इति चिन्तयामश्चेत् सर्वथा अशक्यमिति वयमेव अनुभवामः। अपि तु तत्र उपविष्टाः ये 200 जनाः अथवा ततोपि अधिकाः जनाः, एतावत्पर्यन्तं सर्वं ये श्रुतवन्तः ते लक्षशः जनाः, एते सर्वे इदानीं यद् गीतापाठं जानन्ति अथवा गीतां पठन्ति तद्गीतापठनं श्रुतियज्ञः एव खलु, नाम श्रवणद्वारा पठनं, श्रवणद्वारा पठनं। श्रुति परंपरा इत्युक्तौ श्रवणद्वारा यत् पठनं भवति, केवलं पुस्तकदर्शनेन पठनं न, अपि तु श्रवणद्वारा पठनं। गुरुशिष्यसम्बन्धे विद्यानां प्रवाहे इदमेव मुख्यं भवति, न केवलं भारतीयानां प्राचीनविद्यानाम् अपि तु सर्वासु विद्यासु श्रवणमेव प्रधानं। श्रुतिपरम्परा यद्यपि वयम् अभिमानेन अस्माकं प्राचीना परम्परा एतावदेव अवगच्छामः, तथापि श्रुतिपरम्परा विश्वे सर्वत्र अस्ति, आसीत्, स्थास्यति। किंच श्रुतिपरंपरा विषये प्रामाणिकी बुद्धिः, श्रुतिपरंपरा विषये आत्मविश्वासः, श्रुतिपरंपरायाः प्रतिष्ठा यादृशी आवश्यकी तादृशी लोके नास्ति। तदर्थम् एषः उपक्रमः श्रुतिपरंपरा नाम्ना किमपि वयं प्रयत्नं कुर्मः, ज्ञास्यामः इति। महान् आनन्दः। श्रुतिपरंपरा स्वरूप अवगमन विषये भवन्तः प्रश्नान् कृत्वा यत् अवगन्तुं प्रयत्नं कृतवन्तः, यच्च वक्तुं मया प्रयतितं तत्सर्वं सर्वेषां लाभाय भवतु। तेन श्रुतिपरंपरा विषये प्रामाण्यबुद्धिः, गौरवबुद्धिः, विश्वासः, प्रतिष्ठा लोके सर्वत्र प्रसिद्धा भवतु। दर्शन विषये इदानीमपि न्यायालयेषु प्रामाणिकबुद्धिः अस्ति। श्रुति परंपरा विषये तादृशी बुद्धिः इदानीं लोके नास्ति इत्यस्य कारणं सत्यं वद इति वेदवाक्यस्य, वेद आदेशस्य आचरणं वयं न कुर्वन्तः स्मः। वयं असत्यभाषणं कुर्वन्तः स्मः इति कारणेन श्रुतिपरंपरा विषये प्रामाण्यं नास्ति। किंच पूर्वं कश्चन वदति चेत् तदपि प्रमाणत्वेन भवति स्म। मां वदन्तु, वयं रामायणं पठामः, महाभारतं पठामः। रामस्य सन्देशं स्वीकृत्य हनुमान् लङ्कां गच्छति। तत्र सीता किमपि पृच्छति वा, किं प्रमाणमिति? रामः एवमेव उक्तवान् वा, रामः अन्यद् उक्तवान् स्यात्, भवान् किमपि अन्यद् वदति इति न। यतोहि शब्दः प्रमाणम्, शब्दः प्रमाणं, वक्ता सत्यमेव वदति इति विश्वासः। कुतः? यतोहि सः
मनुष्यः अस्ति, सः भारतीयः अस्ति, सः धार्मिकः अस्ति, सः सत्यमेव वदति, सः असत्यं नैव वदति इति कारणेन यथा प्रत्यक्षदर्शनं प्रमाणं भवति तथैव श्रवणमपि प्रमाणं भवति, शब्दज्ञानमपि प्रमाणं भवति इति स्थितिः भारते विश्वे च पूर्वम् आसीत्। वयं तत्र तत्र पश्यामः सत्यसन्धः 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 इति, राजानः सत्यसन्धानः आसन्। तत्र सत्यसन्धिः इत्युक्तौ शब्दाधीनः सन्धिः। अस्तु, महान् सन्तोषः। श्रुतिपरम्परायाः विषये लघु समये किञ्चित् वक्तुं मया प्रयतितं, तत्सर्वं कृपया सावकाशं तत्र यत् फल्गु तत्सर्वं त्यक्त्वा तत्र यत् गुणवत् तत् स्वीकुर्वन्तु इति सम्प्रार्थ्य अहं विरमामि। धन्यवादः महोदय। अनेके धन्यवादाः आचार्याः। भवतां बोधनेन वयं धन्याः, अनुगृहीताः, भाग्यवन्तः। शान्तिमन्त्रेण अधुना विरमामः। ओम तथैव, धन्यवादः। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः।